श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरि ओम। यथा कृष्णे स्थिताय सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। इतः परं चतुर्थाध्यायः। चतुर्थाध्याये वयं वेगेन पठामः। किमर्थं भवतां परीक्षा अपि आसन्नतरा अस्ति इति कृत्वा अहं चतुर्थाध्याये सारं भवन्तः चतुर्थाध्याये पूर्वमेवं प्रदर्शितम् औपनिषदः पुरुषः प्रतिपादितः। पूर्वम् औपनिषदः पुरुषः तृतीयाध्याये निरूपितः। नाम उपनिषन्मात्रवेद्यत्वं तस्य उक्तम्। तस्य नेति नेत्यात्मा इति नाम कृतम्। तस्य प्रतिपादने इदमित्थमिति वक्तुं न शक्यते, परन्तु इदन्न इति अन्ततो गत्वा यत् परिशिष्यते तदेव इति नेति नेत्यात्मा विज्ञानमानन्दं ब्रह्म इति अन्ततो गत्वा तृतीयाध्यायस्य नवमब्राह्मणे विज्ञानमानन्दं ब्रह्म इत्यत्र नेति नेत्यात्मा इत्यारभ्य विज्ञानमानन्दं ब्रह्म इति पर्यन्तं तस्य निर्देशः कृतः। ततः तस्य कुत्र पर्यवसानं विज्ञानम् आनन्दं ब्रह्म इत्यत्र पर्यवसानं कृतम्। एवमेव नवमब्राह्मणे स्मर्यते वाक् इत्यादि देवताः अपि देवताद्वारा वाग् इत्यादि देवताद्वारा सविशेष ब्रह्म निरूपणं कृत्वा तद्वारा विज्ञानमानन्दं ब्रह्म प्रथमं सर्वत्र श्रुतिषु उपनिषत्सु इयमेव रीतिः खलु। सविशेष ब्रह्म निरूपण पूर्वक परब्रह्म तत्व प्रतिपादनं सर्वेषाम् उपनिषद्वाक्यानां सम्मतं वर्तते। तेनैव रूपेण पूर्वस्मिन् ग्रन्थे प्रतिपादितम्। इदानीं किं वदति विदेहाधिपतिः यः जनकः कदाचित् राजसभायाम् आसीत्। तदा याज्ञवल्क्यः राजानं द्रष्टुम् आगतः। तदा जनकः वदति, विदेहराजा जनकः वदति, याज्ञवल्क्य कथमसि कुशलीयसि इत्यादिकं पृष्ट्वा पूर्वं गवां सम्पादनार्थम् आगतः। गवां सम्पादनार्थं पूर्वं तु गोकामा वयं तत्र पूर्वं तृतीयब्राह्मणे आदौ उक्तं खलु गोकामा वयग्स्म इति। किमर्थम् आगतः इत्युक्ते वयं गोकामाः इत्युक्तवान् खलु। इदानीं पुनः जनकः पृच्छति, किम् इतोपि गावः अपेक्षन्ते वा, पशवः गावः अपेक्षन्ते वा इति पृच्छति। तदा गाम् अभिलषित्वा गाः अभिलषित्वा अत्र मम राज्यं प्रति आगतोऽसि उत सूक्ष्मान् प्रश्नान् मत्तः भवान् वाञ्छसि वा इति जनकः पृच्छति। नाम केवलं गोरूपधनार्थम् आगतो वा अतः विचारार्थम् आगतो वा इति जनकस्य प्रश्नस्य सारः। मत्तः अहं सूक्ष्मान् प्रश्नान् पृच्छामि, भवान् वा पृच्छति, अहं वा पृच्छामि, तद्विषये विचारार्थम् आगतो वा इति जनकः वदति। तदा याज्ञवल्क्यः समाधानं वदति, मम उभयमपेक्षते, गावः अपि अपेक्षन्ते, सूक्ष्माश्च प्रश्नाश्च अपेक्षन्ते इति समाधानं वदति। तदनन्तरं याज्ञवल्क्यः जनकेन सह एवं वदति, हे जनक, भवान् बहुभिः आचार्यैः बहूनाम् आचार्याणां सेवां कृतवान् असि। जनकः स्वबाल्यकालादारभ्य
अनेकेषां गुरुचरणानां वाक्यानि श्रुतवान्, अनेकेषां सेवाञ्च कृतवान्। ते सर्वे किं किम् उक्तवन्तः तत्सर्वम् अहं श्रोतुमिच्छामि। भवान् यान् श्रेष्ठान् मिलितवान्, ते सर्वे भवन्तं यं विशेषम् उक्तवन्तः तन्मह्यं ब्रूहि। तदा जनकः वदति, शिलिनी पुत्रः कश्चित् जित्वा नामकः आचार्यः आसीत्। शिलिनी पुत्रः कश्चित् जित्वा नामकः आचार्यः, सः मह्यं वाग्वै ब्रह्मा इति उपदिदेश। वाग्वै ब्रह्मा इति अनिरुद्ध कृष्णेन्दु, अहं भवतां समयः न्यूनः अस्ति इति कृत्वा शार्ट्कट् वदामि। इदं भवन्तः नोट्स् रूपेण स्थापयन्तु। इदं भवन्तः प्रश्नं चिन्तयति, इदमेव गृहीतुं शक्यते। अहं चतुर्थाध्याय सारसङ्ग्रहं वदन्नस्मि। अस्तु। कुतः 10 दिनाभ्यन्तरे अस्माभिः भवतां प्रथमतालिकायां परीक्षा खलु। आमां सत्यं। तावदभ्यन्तरे अहं चतुर्थाध्यायं सङ्ग्रहेण समापयामि। अपेक्षया विस्तरेण अनन्तरं पश्यामः। मुख्यान् अंशान् अहं क्रोडीकृत्य स्थापितवान्, तद् श्रावयामि। इदानीं सः किम् उक्तवान्, भवान् बाल्यप्रभृति बहून् वृद्धान् सेवितवान् असि, तैः वृद्धैः बहून् अंशान् ज्ञातवान् असि, तैः वृद्धैः भवता यत् ज्ञातं तद् मह्यम् उपदिश इति पृष्टे, तदा जनकः उपदिशति, शिलिनिपुत्रः जित्वा नामकः आचार्यः माम् एवम् उपदिदेश वाग्वै ब्रह्मेति, वाग्देवता एव ब्रह्मा इति मह्यम् उपदिष्टवान्। तदा याज्ञवल्क्यः मात्रा पित्रा आचार्येण च सुरक्षितः सुशिक्षितः यथा उपदिशति तथा खलु आचार्येण सम्यक् वदति। मात्रा पित्रा आचार्येण एकः योग्यः बालः नाम योग्यः पुरुषः कदा भवति, सः मात्रापि सुरक्षितः सुशिक्षितः, पित्रापि सुशिक्षितः, आचार्येणापि सुशिक्षितः चेत् सः कथं निपुणो भवति। येषु त्रिषु एकः सम्यक् शिक्षणं ददाति चेदपि पुरुषः अत्युत्कृष्टो भवति। कदाचित् एभिः त्रिभिः मात्रापि सुशिक्षितः, पित्रापि सुशिक्षितः, आचार्येणापि सुशिक्षितः पुरुषः, तादृशः पुरुषः मह्यम् उपदिशति चेत् कियान् लाभो भवति खलु। आजकल अद्यत्वे भवताम् अस्माकं पास् मार्क् किं 35 खलु। गवर्नमेंट मध्ये 35 मध्ये अयं कियात् पठति 10% पठति। 10% पठित्वा सः अग्रे उपाध्याय कुले प्रविश्य इतरान् छात्रान् अहं बोधयामि इति प्रवर्तते। तेन कियत् पठितं 10% एव पठितं। 10% तः छात्रः कियत् गृह्णाति ततः 10% गृह्णाति। शतात् अनेन कियत् पठितं 10% पठितं। दौर्भाग्यवशात् अयम् अध्यापको जातः। इतः यथा गुरुः तथा शिष्यः। इतः यः 10% पठितवान् ततः 10% एव गृह्णाति छात्रः। सोऽपि श्वः अध्यापको भविष्यति। ततः 10% आहत्य किं भविष्यति, एते सर्वे कृत्वा विद्यायाः आलये विद्यायाः लयम् आरभन्ते। एवमेव खलु। अतः तथा न अयम्। मात्रापि सुशिक्षितः, पित्रापि सुशिक्षितः, आचार्येणापि सुशिक्षितः कश्चित् पुरुषः यावत् सम्यक् यथा समीचीनम् उपदिशति तथा शैलिनी अयं जित्वा नामकः शिलिनिपुत्रः यः जित्वा नामकः आचार्यः सः तुभ्यं सम्यक् उपदिष्टवान्। वाग्वै ब्रह्मेति, वाग्देवता एव ब्रह्मा इति सम्यक् उपदिष्टवान्। वाग्देवतानुग्रहो नास्ति चेत् वाग्देवतानुग्रहो नास्ति चेत् वाक्यार्थे एव सम्यक् न गृह्यते चेत् ऐहिक आमुष्मिक पुरुषार्थ सिद्धिः कस्यापि न भवति। तदा मूकस्य
कथञ्चित् प्रयोजनं न लभ्यते खलु तद्वत् मूकस्य यथा प्रयोजनं न लभ्यते वाग्देवता रहितस्य कस्यचिदपि ऐहिक आमुष्मिक पुरुषार्थो न लभ्यते इति कृत्वा शिलिनिपुत्रः यः जित्वा नामकः आचार्यः सः तुभ्यं सम्यगेव उपदिदेश इत्युक्तवान् तदा परन्तु शिलिनिपुत्रः जित्वा नामकः आचार्यः भवन्तं वाग्वै ब्रह्म इति उपदिष्टवान् सम्यगेव तस्य ब्रह्मणः आयतनं नाम शरीरं किं तस्य ब्रह्मणः प्रतिष्ठा आश्रयः कः इति उपदिदेश वा इति पृष्टवान् नाम इदानीं यद् वाग्वै ब्रह्म इति उपदिष्टं तस्य ब्रह्मणः आयतनं किं तस्य ब्रह्मणः आश्रयः कः आयतनं नाम शरीरम् आश्रयो नाम प्रतिष्ठा नाम आश्रयः इति राजानं याज्ञवल्क्यः पृच्छति तदा जनकः वदति सः किमपि मां मह्यं नोपदिष्टवान् सः एतावदेव उपदिष्टवान् तदा याज्ञवल्क्यः वदति अस्य ब्रह्मणः आयतनं प्रतिष्ठां च उपदिष्टवान् वा जित्वा नामकः आचार्यः इति पृष्टे तदा वदति नोपदिष्टवान् भवान् एव उपदिशतु तदा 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 याज्ञवल्क्यः वदति हे राजन् इदं यद् ब्रह्मोपासनं तेन जित्वा नामकेन आचार्येण तुभ्यम् उपदिष्टं तद् एकपादोपासनमेव नाम एकस्य चत्वारः पादाः भवन्ति खलु अत्र पादो नाम ज्ञायते वा एकस्य रूप्यकस्य चत्वारः पादाः भवन्ति खलु चत्वारः पादाः कथम् एकस्य रूप्यकस्य पावला इति पाव् अर्धं मुप्प हलो श्रूयते आन्ध्रभाषायां किमुच्यते पावु अर्धं मुप्पावला एकं नाम 25%, 50%, 75%, 100%. तद् पादशब्देन तदुच्यते अत्र एकस्मिन् पादे एकं रूप्यकं स्वीकृतं रूप्यके पूर्वं 5 पैसा 10 पैसा आसीत् ज्ञायते वा पैसाकारः आसीत् तत्र 25 पैसा अपि आसीत् ज्ञायते वा पूर्वमासीत् खलु 25 एकस्य रूप्यकस्य मध्ये 25 पैसा कियत् भवति चत्वारः 1/4 खलु 1/4 खलु 1/4 पाव् इत्युच्यते हिंदी भाषायां पाव् तदनन्तरं 1/2 1/3 1/4 तदा 1/4 इत्यस्य एकः पादः 1/2 द्वितीयः पादः 1/3 तृतीयपादः 1/4 चतुर्थपादः इति एकस्य रूपकम् इदानीं यः जित्वा नामकः आचार्यः तुभ्यं वाग्देवता वाग्वै ब्रह्म इति यद् उपदिष्टवान् तद् एकमेव पादम् उपदिष्टवान् इतोपि पादत्रयम् अवशिष्टं वर्तते इति समाधानम् उक्तवान् ब्रह्मोपासनम् इतोपि पादत्रयं त्वया ज्ञातव्यम् उपासनीयं च इति याज्ञवल्क्यः जनकम् उपदिदेश तदा राजा जनकः याज्ञवल्क्यं प्रार्थयते मां तान् त्रीन् पादान् मह्यम् उपदिश इति पृष्ठे प्रार्थितः सन् अनुग्रहबुद्ध्या याज्ञवल्क्यः इदानीम् उपदेशम् आरभते वाग्वै ब्रह्म इत्यत्र वाग्वै ब्रह्म इत्यत्र वागीन्द्रियं यद्वर्तते तत्र किं पृष्टम् आयतनम् आश्रयः द्वयं पृष्टं खलु आयतनं प्रतिष्ठा आयतनम् एकम् आयतनं नाम शरीरं पृष्टं प्रतिष्ठा नाम आश्रयश्च उक्तः कुत्र प्रतिष्ठितो भवति इति तत्र वाग्वै देवता इति वाग्वै देवता इत्यत्र वाग्ब्रह्म इत्यस्य नामकरणं कुर्मः वाग्ब्रह्म वर्तते यत् वाग्ब्रह्मणः शरीरं किं वागीन्द्रियमेव इति समाधानम् उक्तवान् वागीन्द्रियमेव वाग्वै ब्रह्म इत्यत्र ब्रह्मणः शरीरम् अव्याकृत आकाशः यः वर्तते सः आश्रयः अव्याकृतः यः आकाशः व्याकृतः आकाशः न अव्याकृतः यः आकाशः सः
अस्य प्रतिष्ठाभूतः अस्य कोऽर्थः एवं रीत्या वाग्वै ब्रह्म अयं वाग्रूपः यः वाग्वै ब्रह्म इत्यत्र उपदिश्यमानं यद् वाग्देवता रूपं ब्रह्म तस्य वागिन्द्रियमेव शरीरम् अव्याकृतः आकाशः तस्य प्रतिष्ठा इति ध्यातव्यमित्यर्थः। ध्याने एकः विशेषः भवतोर्मुखं न दृश्यते। ध्याने एकः विशेषः ध्याने यथार्थ स्थितिर्नापेक्षते। अवगतं वा? ध्याने वस्तु यथा भवति तथैव ध्यातव्यमिति कोऽपि निर्बन्धो नास्ति। यथा ध्यायति तथा वस्तु सिद्ध्यति इति विशेषः। यथा ध्यायति तथा वस्तु सिद्ध्यति इत्यर्थः। एवञ्च अव्याकृत शरीरं वागिन्द्रियमेव शरीरम् अव्याकृतः आकाशः आश्रयः प्रतिष्ठा इति समाधानमुक्त्वा तस्य वागिन्द्रिये ब्रह्मत्वदृष्ट्या उपास्यमानस्य तत्र नामकरणमपि कृतं। तस्य ब्रह्मणः प्रज्ञा इति नाम। यद्वागिन्द्रिये ब्रह्मदृष्ट्या इदं भवता न विस्मर्तव्यं। यत्र वाग्वै ब्रह्म मनोब्रह्म इत्यादिकम् उच्यते तत् प्रतीकोपासनम् उच्यते। प्रतीकोपासने प्रतीकमेव मुख्यं। यद्दृष्टिः क्रियते तद् न। उदाहरणार्थं शालिग्रामः अस्ति खलु, शालिग्रामे विष्णुबुद्धिः, तत्र शालिग्रामेव मुख्यः। भगवान् कः? शालिग्रामे विष्णुर्न, शालिग्राम एव विष्णुः। शालिग्राम तत्र एवं तत्र शालिग्रामे चतुर्भुजः शङ्खचक्रधारी अस्ति इति चिन्तनं क्रियते चेत् न। तदपेक्षया मुख्यं किम्? अयं यः शालिग्रामः अथवा यत् शिवलिङ्गं वर्तते स एव परमात्मा, ध्येयं तदेव। द्वैतिनां कः पक्षः? शालिग्रामे विष्णुः अस्ति इति। अस्माकं शालिग्राम एव विष्णुः। अनयोः महान् इदानीं बहवः अद्वैतिनः अपि भ्रान्त्या एवं वदन्ति शालिग्रामे विष्णुरस्ति इति। शालिग्रामे विष्णुर्नास्ति, शालिग्राम एव विष्णुः। प्रतीकोपासने प्रतीकमेव मुख्यम्। यदा प्रतीकं स्वीकृत्य काचित् उपासना क्रियते, शिवलिङ्गे शिवो नास्ति, शिवलिङ्ग एव शिवः। गणपतौ गणपति उपासना गणपति प्रतिमा गणपतिरेव, विग्रहे देवो न भवति। अस्माकं मते विग्रह एव देव। कुतः? तत् प्रतीकोपासनं। विग्रहे देवः इति भवति तद् सम्पदुपासनम् इत्युच्यते। तत् तावत् क्लिष्टं। सम्पदुपासना, प्रतीकोपासना, ब्रह्मोपासना इति अनेकाः उपासनाः सन्ति। तत्र इदानीं प्रतीकोपासने अहङ्ग्रहोपासनम् इत्युच्यते। अहङ्ग्रहोपासनम् इति अन्यत्। प्रकृते अहङ्ग्रहोपासनं नास्ति, प्रतीकोपासनम् इत्युच्यते। प्रतीकोपासने किं मुख्यं? प्रतीकमेव मुख्यं। वाग्वै ब्रह्म इत्यत्र वाग्रूपे प्रतिमा तस्य किं नाम उक्तं? प्रतीके। वाग्रूपे प्रतीके ब्रह्मदृष्टिः नाम कस्य प्राधान्यं? प्रतीकस्य प्राधान्यम् अवगन्तव्यम्। अतएव वागिन्द्रियमेव शरीरं। तस्मिन् वागिन्द्रिये यद् ब्रह्मदृष्टिः क्रियते तस्य ब्रह्मणः नाम वर्तते प्रज्ञा इति। प्रज्ञा इति नामकरणे तया दृष्ट्या उपासनीयमित्यर्थः। मम वागिन्द्रियमेव अस्य ब्रह्मणः शरीरम् इदम् अस्य अव्याकृतः। वाग् शब्दस्तु आकाशे तिष्ठति, अतः अव्याकृतः आकाश एव अस्य प्रतिष्ठाभूतः। प्रतिष्ठा नाम अल्टिमेट् गोल् इत्यर्थः। आश्रयः तस्य ब्रह्मणः नाम वर्तते प्रज्ञा इति। एवं रीत्या उपासनं कर्तव्यम्। एवं रीत्या उपासने सः कुतः? वाचा खलु सर्वान् विषयान् जानाति। एवम् उपासकस्य तदेव वाग्ब्रह्मोपासनः। एकनिमिषम्। सर्वे इदानीं गुरुचरणादयः महान्तः पण्डिताः सन्ति। महतां पण्डितानाम् आदरः किमर्थं क्रियते? तेषां मुखे सरस्वती तिष्ठति इत्येव खलु अस्माकम् आदरः। अतः
वाग्देवतानुग्रहवशात् लोके लोकाः पूज्यन्ते इति स्थितिरस्ति खलु। धनिका वस्तुतः अद्यत्वे धनस्य प्राबल्यम् अधिकं जातं, तथापि धनिकः अस्ति, पार्श्वे विद्यावान् अस्ति चेत् यद्यपि धनिकस्य बलं वर्तते, तथापि विद्यावतः पुरुषस्य निकटे सावधानं तिष्ठन्ति। कुतः? वाग्देवतायाः उपरि आदरः अधिकः इति तदेव वदन्ति। इदानीं वाग्ब्रह्मोपासकः, इदानीं यः उपासकः सः जीवन्नेव देवतादात्म्यभावं प्राप्य शरीरपातानन्तरं तद्देवतास्वरूपं प्राप्नोति। इदानीं सः कदाचित् अदृष्टो एतादृश उपासनासु मरणानन्तरमेव बलं लभ्यते, परन्तु तत्र कः विशेषः? जीवन्नेव सः वाग्देवता तादात्म्यं प्राप्नोति, अतः तस्य महती कीर्तिरायाति। विद्वान् तस्य मुखे सरस्वती वर्तते इति कीर्तिरायाति। एवमेव तस्य शरीरपातानन्तरं साक्षात् तद्देवतास्वरूपमेव प्राप्नोति। अनेन उपदेशेन अत्यन्तं सन्तुष्य जनकः इदानीं गोसहस्रं याज्ञवल्क्याय अदात्। इदानीं याज्ञवल्क्यः वदति, अहं संक्षेपेण वदामि। इदानीम् आरम्भे पृष्टवान् खलु, भवान् गवां कृते आगतो वा, गोदक्षिणां नेतुम् आगतो वा, अहोस्वित् विचारार्थम् आगतो वा इति पृष्टे उभयार्थमिति समाधानम् अवोचत्। तत्र विचारे प्रश्नान् अपृच्छत्। अस्य याः जिज्ञासाः आसन्, जनकस्य याः जिज्ञासाः आसन्, ताः जिज्ञासाः याज्ञवल्क्येन शामिताः इति कृत्वा तस्मै गोसहस्रं दत्तवान्। तदा वदति, कृतार्थम् अकृत्वा धनं न स्वीकर्तव्यं, भवन्तं कृतार्थम् अकृत्वा मया धनं न स्वीकर्तव्यमिति मम पित्रा आदिष्टमस्ति इति इदानीं याज्ञवल्क्यः वदति। तर्हि इदानीं गोसहस्रं न स्वीकृतवान्, तेन किं ज्ञायते, इतोपि विचारः अपेक्षते इति भवति इति कृत्वा इदानीं गोसहस्रे दत्तेपि याज्ञवल्क्यः न स्वीकृतवान्। तदा वदति, तर्हि विचार एतावता भवान् यावत्पर्यन्तं कृतार्थो न भवति। कृतार्थ नाम परब्रह्मज्ञानमेव। कृतम् अर्थं येन, पश्यन्तु, मया मत्कृते 1,00,000 रूप्यकं दीयते चेत् अहं कृतार्थो भवामि वा? अग्रिममासे पुनः 1,00,000 रूप्यकम् अपेक्षते। कृतार्थशब्दस्य कृतम् अर्थं येन, इतः परं कृतं नाम भूतार्थे खलु क्तप्रत्ययः, इतः परं कर्तव्यं नास्ति इत्यर्थः। कृतकृत्यता नाम यत्र इतः परं यत्र कर्तव्यता नास्ति तत्रैव कृतकृत्यता वास्तविकी भाति। परन्तु इदानीं कृतकृत्यता नास्ति, इतोपि प्रष्टव्याः प्रश्नाः सन्ति इति कृत्वा त्वां कृतकृत्यं कृत्वा अहं गोसहस्रं नेष्यामि इति समाधानम् अवोचत् याज्ञवल्क्यः। तदा याज्ञवल्क्यः पुनः पृच्छति, शिलिनिपुत्रः यः जित्वा नामक आचार्यः पुनः किम् उपदिष्टवान् इति याज्ञवल्क्येन पृष्टे। तदा जनकः वदति, तेन न, इदानीं भवता तु जनकेन अनेकेषां सकाशात् अनेकान् विषयान् ज्ञातवान् असि भवान् जनकः। अतः इतः परं जित्वा नामकेन आचार्येण यद् ज्ञातं तदुक्तम् इतः पूर्वम्। इदानीम् अन्यस्मादपि किञ्चित् विशेषः श्रुतो वा इत्युक्तौ जनकः वदति, शुल्पः इति कश्चित्, शुल्पः नाम कश्चित् आचार्यः, तस्य पुत्रः आसीत् उदङ्कः नाम। उदङ्कः शुल्पपुत्रः कश्चित् उदङ्को नाम, सः मां प्राणो वै ब्रह्म इति उपदिष्टवान् इति। तदा याज्ञवल्क्यः पूर्ववदेव प्रश्नं पृच्छति, अस्य प्राणो वै ब्रह्म इति प्राणब्रह्मणः आयतनं किं, प्रतिष्ठा का इति पृच्छति। तस्य पूर्ववदे नामापि, पूर्वं वाग्वै ब्रह्म इत्यत्र एकं रहस्यनाम वर्तते, प्रज्ञा इति। वाग्ब्रह्मणः रहस्यनाम किं, प्रज्ञा इति रहस्यनाम इति मुख्यम्। इदं पूर्वमपि वक्तव्यं, मया विस्मृतं। परोक्षप्रिया इव हि देवाः इति। देवानां यदा उपासनं क्रियते स्वनाम्ना किं उपासना न कर्तव्या इति। परोक्षप्रिया इव हि देवाः, किञ्चित् तेषां
डैरेक्ट् न गन्तव्यं, परोक्षरूपेण गन्तव्यं। नाम इन्द्रः इत्युक्तौ इन्द्रः इति साक्षात् न वक्तव्यं। भवान् शत्रुजिदसि, वृत्रासुरं यः हतवान्, एवं यः अग्नेर्मित्रो वर्तते, एवं रीत्येव तस्य उपासनं कर्तव्यम्। अन्यथा एवं शब्दान्तरेण तस्य व्यवहारः कर्तव्यः। इदानीं सः पृच्छति किं सः किमुपदिष्टवान्? शुल्बस्य कुमारः उदङ्कः प्राणो वै ब्रह्म इत्युपदेश। प्राणो वै ब्रह्म इत्युपदेशानन्तरं तस्य आयतनं किं, तस्य प्रतिष्ठा का, तस्य रहस्य नाम किम् इति पृष्टे याज्ञवल्क्यः पूर्वदेव लेदु पूर्वः सः नोपदिष्टवान्। शुल्बकुमारः यः उदङ्कः प्राणो वै ब्रह्म इत्येतावत्पर्यन्तमेव उपदिष्टवान्, अग्रिमं नोपदिष्टवान् इति पृष्टे पुनः समाधाने उक्ते समाधानं वदति। अत्र शरीरं किं वक्तव्यम्? प्राणब्रह्मणः प्राणवायुरेव शरीरं, प्राणब्रह्म खलु, अतः प्राणवायुरेव अस्य शरीरं वर्तते। आकाश एव आश्रयो। पूर्वं तु अव्याकृतः आकाशः आसीत्, इदानीं सामान्यतः व्याकृतः आकाशः आश्रयो वर्तते। अस्य प्रियः इति अस्य नाम वर्तते। रहस्य नाम पूर्वं प्रज्ञा, इदानीं प्रियः इति अस्य नाम वर्तते। प्रियम् इति वा प्रियः इति वा? एभिः त्रिभिः गुणैः नाम प्रतिष्ठा, आश्रय, नाम सहित प्राणब्रह्मोपासनं कर्तव्यम्। नाम प्राणब्रह्मोपासने तस्य आश्रयः कः इति योजनीयं, तस्य प्रतिष्ठा का इति योजनीयं, तस्य नाम किम् इति योजयित्वा एव उपासनं कर्तव्यम्। एवं यः प्राणब्रह्मोपासनं करोति तं सर्वे प्राणिनः पूजनं कुर्वन्ति। अयं यः प्राणब्रह्मोपासकः, प्रियनामक प्राणब्रह्मोपासकः यः, सः दीर्घायुष्मान् भवति। जीवन्नेव सः उपासना बलवशात् देवता तादात्म्यं पूर्वं तु मरणानन्तरं देवता तादात्म्यभावमासीत्। अस्य प्राणब्रह्मोपासनस्तु विशेषः, सः जीवन्नेव दीर्घायुष्मान् भवन् जीवन्नेव देवता तादात्म्यमपि प्राप्नोति। देहत्यागानन्तरम् उपासना देवता ऐक्यं प्राप्नोति इति याज्ञवल्क्यः समाधानम् अवोचत्। इदानीम् अन्तिमम् अत्र एवं क्रमेण उपचलति। एवं पुनः याज्ञवल्क्यः पृच्छति, अन्यं कम् आचार्यं भवान् सेवितवान्, सः किम् उपदेशः इति पुनः याज्ञवल्क्यः पृच्छति। तदा जनकः वदति, चक्षुर्वै ब्रह्म। इदं कः उपदेशवान्? गर्दभीवीपितः तस्य नाम गर्दभीवीपितः। पश्यतु, प्राचीनानां महर्षीणां नामानि विचित्राणि भवन्ति। अद्यत्वे किं कुर्वन्ति? राम कृष्ण इत्यादिकं कुर्वन्ति। कस्यापि महर्षेः राम कृष्ण इति नाम नास्ति। पश्यन्तु, वाल्मीकिः सर्वम् अद्यत्वे टिङ्कु किङ्कु आगच्छन्ति खलु, तद्वदेव इदानीं एकस्मिन् काले तथा आसीत्। इदानीं कस्य अर्थः? गर्दभीविपीतः इति तस्य नाम। कस्यापि अर्थो नास्ति। पूर्वं जित्वा नामकः आचार्यः, अनन्तरम् उदङ्को नाम आचार्यः, शुल्को नाम आचार्यः। हलो, विचित्राणि नामानि। अयं गर्दभीविपितः इति मन्ये। गर्दभीविपीतः इति नामकः आचार्यः किमुपदिष्टवान्? चक्षुर्वै ब्रह्म। मया किञ्चित् अशुद्धमुच्यते। बर्कः नाम आचार्यः चक्षुर्वै ब्रह्म इति। गर्दभीविपीतः नाम आचार्यः श्रोत्रं ब्रह्म इति। सत्यकामः इत्याचार्यः मनः ब्रह्मेति। शाकल्यः विदग्धः शाकल्यः हृदयं ब्रह्मेति उपदेशः इत्युक्तवान्। सर्वत्रापि पूर्वदेव दैः सर्वैः याः उपासनाः उक्ताः ताः सर्वाः अपि उपासनाः एकपादाः एव। तत्र एकैव पादः तैः उपदिष्टः, इतोपि पादत्रयम्। अतएव पादत्रयं पश्यतु, एकं पादत्रयं नाम एकम् आयतनं प्रतिष्ठा नाम आहत्य 4 पादानि जातानि। अवगतं वा?
तैः तैः सर्वैः एक पादः उपदिश्यते मया अवशिष्टपादत्रयम् अवशिष्टपादत्रयं किम् एकः एकमायतनं प्रतिष्ठा नाम प्रतिष्ठा नाम इदानीं तस्य चक्षुर्ब्रह्म इत्यस्य उपासनस्य चक्षुरिन्द्रियमेव शरीरम् आकाशः आश्रयः सत्यम् इति नाम श्रोत्रब्रह्मणः श्रोत्रेन्द्रियमेव आयतनम् आकाशः प्रतिष्ठा अनन्तमिति नाम मनोब्रह्म इति देवतायाः मनः आयतनम् आकाशः प्रतिष्ठा आनन्दम् इति आनन्दः इति नाम उपनिषन्नाम हृदयब्रह्मणः हृदय एव आयतनम् आकाशः प्रतिष्ठा स्थितिः इति रहस्यनाम एवं सविशेषब्रह्मोपासनं ये कुर्वन्ति ते जीवनकाले एव देवतातादात्म्यभावं प्राप्य देहपादानन्तरं तत्तद्देवता स्वरूपेण एकीभवन्ति इति प्रथमब्राह्मणेन निरूपितः अंशः। अद्य पर्याप्तं, श्वः द्वितीयब्राह्मणं पठामः। अत्र कति ब्राह्मणानि सन्ति? एकैकस्मिन् दिने एकैकं ब्राह्मणं समापयामि। ओम आचार्य। शांति शांति शांति। हरि ओम तत्सत्। श्री रामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।